च सन्तुष्टः तस्य कार्यं न विद्यते न चास्य सर्वभूतेषु कच्चिदर्थव्यपाश्रयः असक्तो ह्यचरन् कर्म परमाप्नोति पुरुषः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि स यत्प्राणं कुरुते लोकस्तनुरपतते नानाव्याप्तमवाप्यव्यं वर्त एव च कर्मणि मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः शङ्करस्य च कर्तास्य उपमन्यामि मां प्रजाः कुर्याद् विद्वान् सर्वासक्ता तीर्थश्लोकसङ्ग्रहम् जोषये सर्वकर्माणि विद्यां युक्तसमाचरान् अहङ्कार विमूढात्मा कर्ताहमिति मन्यते गुणागुणेषु वर्तन्त इति मत्वा न सज्जते तान् कृष्णविदो मन्दान् कृष्णविद्य विचालयेतो युध्यस्व विगतस्वरः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः शारीरं तप उच्यते स्वाध्यायाभ्यसनं चैव वाग्ययं तप उच्यते तपोमानसमुच्यते अकलाकाङ्क्षिभिर्युक्ते सात्विकां परिचक्षते
प्रोक्तं राजसं चलमध्रुवम् परसोच्चातनार्दावा तत्तामसमुदाहृतम् देशे काले च पात्रे च तद्दानं सात्विकं श्रुतम् दीयते च परिक्लिष्टं तद्दानं राजसंस्कृतम्